ओम व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंसभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। सर्वेभ्यः एतस्य आङ्ग्लनववर्षस्य व्यावहारिकस्य वर्धापनानि अभिनन्दनानि च समर्प्यन्ते। भवन्तः यथा जानन्ति महाभाष्यस्य तृतीयाध्यायस्य पाठः प्रचलति। ह्यस्तनात् चतुर्थपादस्य आरम्भः सञ्जातः तृतीयाध्यायस्य, यस्य अद्य द्वितीयं सूत्रं वर्तते। क्रियासमव्यवहारे लोट लोटो हि स्वौ वाच तद्ध्वमोः इति सूत्रमस्ति। एतस्मिन् सूत्रेऽपि धातुसम्बन्धे प्रत्ययः इत्यस्मात् सूत्रात् धातु संबंधे इत्यांशस्य अनुवृत्तिर्भवति। क्रिया समव्यवहारस्य तात्पर्यं भवति पौनःपुन्यं भृशार्थो वा। पौनःपुन्यं भृशार्थः अतिशयार्थः। एतौ अर्थौ क्रिया संव्यवहार इति पदेन गृह्येते। क्रिया संव्यवहार इति प्रकृत्यर्थ विशेषणमस्ति, न तु प्रत्ययार्थ विशेषण। समव्यवहार विशिष्ट क्रिया वाचकात् धातोः लोट लकारः भवति। सर्वेषु कालेषु नाम भूतकालेऽपि भविष्यत्कालेऽपि वर्तमानकालेऽपि। अतएव अयं लोट लकारः अनेन सूत्रेण विहितः। सर्वेषां लकाराणाम् अपवादः भवति। अर्थात् क्रियासमव्यवहारः अर्थः यदा गम्यमानः भवति तदा तस्मात् धातोः लोट लकारस्य विधानं भवति। तस्य च लोटः ही स्व इत्येतौ आदेशौ भवतः। लोटः स्थाने ही इति आदेशः, स्व इति आदेशः इति एतौ आदेशौ भवतः। तद्ध्वं भाविनस्तु वा भवतः। अर्थात् यस्य स्थाने तो इति भवति, ध्वम इति भवति, तस्य तत्र तौ त इति आदेशः ध्वम इति आदेशः विकल्पेन भवतः। अत्र प्रश्नः भवति, यत्र योग विभागः अत्र कर्तव्यः। एकः योगः स्यात् क्रियासमव्यवहारे लोट भवति, अपरः तत्र योगः स्यात् लोटः हि स्वौ। लोट इत्येव लोट धर्माणो हिस्सो भवतः इत्यर्थः। तो लोटो हिस्सो इति योगस्य अर्थः भवति लोट धर्माणौ हिस्सौ भवतः। तेन आत्मनेपद परस्मैपदत्वं भेदेन अवतिष्ठते। आत्मनेपदस्य भेदः भवति, परस्मैपदस्यापि भेदः भवति। तिङ्त्वं च द्वयोरपि भवति, द्वयोरपि तिङ्त्वमपि भवति। यथा लुनी हि लुनी इत्येवं लुनाति।
अत्र लुनीः लुनीः इति यत् स्वरूपं वर्तते लोट लकारस्य तत्र अनेनैव लोट लकारः अर्थात् परस्मै पद विषये तत्र तिङां हि इति भवति आत्मनेपदे तत्र तत्र ता आतां च इत्यत्र तत्र स्व इति भवति अतएव लुनीः लुनीः इत्येवं लुनाति इमौ लुनीतः इमे लुनन्ति लुनीः लुनीः इत्येवं लुनासि युवां लुनीथः युवं लुनीथः अथवा लुनीत लुनोत यूयं लुनीथ एव रूपेण भवति लुनीत लुनीत इति एव इत्येव यूयं लुनीथ यतोहि अत्र लुञ् धातुः उभयपदी वर्तते अतएव आत्मनेपदस्य परस्मैपदस्य उभयोः पदयोः रूपाणि यत्र दर्शितानि अनेन सूत्रेण विहितानां तत्र प्रत्ययानाम् इत्येवम् अहं लुनामि आवां लुनीथः वयं लुनीमः भूते लुनीः लुनी इत्यहम् अहम् अलावात् अलावीत् अलाविष्टाम् अलाविषुः एवं एव तत्र मध्यम पुरुष विषये उत्तम पुरुष विषयेपि उदाहरणानि तत्र चिन्तनीयानि भविष्यत् कालेपि लुनीः इत्येवं लविष्यति लविष्यतः लविष्यन्ति यथा अत्र प्रथम पुरुषे एवं लविष्यसि लविष्यतः लविष्यत लविष्यामि लविष्यावः लविष्यामः एवं तत्र रूपाणि चिन्तनीयानि आत्मनेपद यथा अधिपूर्वक इंग धातुः अत्र अधीश अधीश इत्येवं अधीते इमौ अधीयाते इमे अधीयते अधीश अधीश इत्येवं त्वम् अधीशे युवाम् अधीयाथे युवम् अधीध्वे अथवा अधीध्नो अधीध्यम् इत्येव यूयम् अधीध्वे अधीश अधि इत्येवम् अधीये आवाम् अधीमहे वयम् अधीवहे वयम् अधीमहे एवमेव तत्र सर्वेषु लकारेषु प्रयोगाः स्वयमेव कल्पनीयाः इत्येवं काशिकाकारः इति व्याचक्षाणः अग्रे कथयति क्रियासमव्याहार अभिव्यक्तौ दुर्वचनम् अयं लोट अपेक्षते अर्थात अनेन सूत्रेण क्रियासमव्याहारे लोट लोटो हिस्सो वाच तद्धमो इति यत् सूत्रं वर्तते तत्सूत्रं तत्र अनेन सूत्रेण विहितः यह लोट लकारः तत्र स्थाने यह हि इति स्व इति ता इति ध्वम इति वा यह कश्चन आदेशः विहितः तत्र क्रियासमव्याहारे द्वे वाच्यत्र द्वित्वं भवति यानी क्रियासमव्याहारे द्वे भवतः यंग प्रत्ययः पुनः अस्मिन् अर्थे विधीयमानः स्वयमेव शक्तत्वात् नापेक्षते उर्वचनम् तो अयं यह प्रयोगः तत्र तत्र नवगण पठितेषु धातुषु विषये चुरादि विषये ण्यजन्त विषये सन्नन्त विषये भवति किन्तु नाम धातु विषयेपि भवति किन्तु यगन्त विषये यंग लुगन्त विषये न भवति कथं तत्र यंग इति प्रत्याहारस्य नारायण यंग इति प्रत्ययस्य क्रियस्य व्याहारे प्रयोगात् पुनः तत्र द्वित्वं क्रियते चेत् तर्हि तत्र पुनरुक्ति दोषः आपतेति इति कृत्वा तत्र यंग प्रत्ययः अस्मिन् एव अर्थे यतो हि विधीयते इति कृत्वा विधीयमानः स्वयमेव शक्तत्वात् तत्र दुर्वचनस्य अपेक्षां न करोति इति कृत्वा तत्र द्वित्वं न भवति इति एवं भूयान् शोभनः विचारः एतस्य सूत्रस्य काशिका ग्रन्थे समायातः वयं तावत् चिन्तयामः एतस्य भाष्य ग्रन्थ विषये भाष्य ग्रन्थोपि यत्र भूयान् शोभनश्च वर्तते अत्र भाष्यकारः एतस्य व्याख्यानं विदधन् तत्र पूर्ववार्तिकारस्य मतं प्रस्तौति
हिस्वयोः परस्मैपदात्मने पदग्रहणं लादेश प्रतिषेधार्थम्। अत्र हि इति यः आदेशः स्व इति आदेशः लोटः स्थाने भवतः तेन परस्मैपदस्य आत्मपदस्य ग्रहणं भवति। अर्थात् लोडादेशस्य परस्मैपदस्य स्थाने हि इति आदेशः आत्मपदस्य लोटः स्थानिकस्य आत्मपदस्य स्थाने स्व इति आदेशः भवति। तो अत्र लादेश प्रतिषेधार्थम् अत्र अर्थात् अत्र परस्मैपदाः तत्र लादेशाः ये तिवादयः ते न भवन्ति इत्यर्थः इत्यपि कल्पनीयः। लोटः स्थाने भवन्ति एवं नास्ति। अर्थात् यत्र परस्मैपदभाविनः लादेशाः तेषां स्थाने अत्र हि इति भवति तेषां विषये एवं आत्मपदस्थानिनः ये तगादयः तेषां विषये अत्र स्व इति भवति एवं कल्पनीयः। अतएव लोटः इति कथनं वर्तते, लोटः हि स्व इति वर्तते इति एतस्य वार्तिकस्य तात्पर्यं वर्तते। हि स्वयोः परस्मैपदात्मने ग्रहणं कर्तव्यं हि परस्मैपदानां यथा स्यात् स्व आत्मपदानाम् अर्थात् परस्मैपदानां विषये लोटः स्थाने हि इति स्यात् आत्मपदानां विषये तत्र लोटः स्थाने स्व इति स्यात् इति तात्पर्यम्। प्रश्नः भवति किं प्रयोजनम्? लादेश प्रतिषेधार्थम् अर्थात् लादेशाः न भवन्ति इति कृत्वा तेषां प्रतिषेधं कृतं वर्तते। लादेशौ हिस्सौ मा भूताम् लादेशौ हिस्सौ मा भूताम् अर्थात् तत्र हिस्सौ लादेशौ लास्थानिकादेशौ लादेश प्रतिषेधार्थम् अर्थात् लादेशस्य प्रतिषेधः भवति। लादेशौ हिस्सौ मा भूताम् हिस्सौ लादेशौ मा भूताम् इति अत्र कथनं भवति। अत्र एतस्मिन् विषये अग्रे अपि चिन्तयति किञ्च स्याद् यदि लादेशौ हिस्सौ स्यात् अर्थात् लकारस्य स्थाने एतौ स्यातां तर्हि किं भवेत्? तिङन्तं पदमिति पदसंज्ञा न स्यात्। अत्र क्षम्यतां तत्र एतस्य व्याख्यानं किञ्चित् भिन्नतया करणीयं वर्तते। अत्र हिस्वोः परस्मैपदात्मपदग्रहणं लादेश प्रतिषेधार्थम् अर्थात् अत्र प्रश्नः एवम् अस्ति यत् लोटः स्थाने पूर्वं परस्मैपदस्य विधानम् अनन्तरं तेषां स्थाने हि इत्यस्य विधानं लोटः स्थाने आत्मपदानां विधानं तेषां स्थाने तत्र स्व इत्यस्य विधानम् एवं रूपेण एतस्य अर्थः कल्पनीयः। हिस्वयोः परस्मैपद आत्मपद ग्रहणं कर्तव्यम् अर्थात् एतेषाम् आदेशानां विषये हि परस्मैपदानां यथा स्यात् स्वः आत्मपदानां स्थाने यथा स्यात्। किं प्रयोजनं? लादेश प्रतिषेधः तत्र लादेश इति स्वरूपं तस्य न स्यात्। लादेशौ हिस्सौ इति मा भूताम् किं च स्यात् लादेशौ हिस्सत्वाम् तत्र तिङन्तं पदम् इति पदसंज्ञा सुप्तिङन्तं मार्गे पदसंज्ञा भवति अत्र पदसंज्ञा न स्यात् एतस्य। तदा उच्यते मा भूदेवं सुबन्तं पदम् इति पदसंज्ञा भविष्यति। कथं स्यात् व्युत्पत्तिः? लकारस्य कृत्वात् प्रातिपदिकत्वं तदाश्रयत्वात् प्रत्ययविधानम् अर्थात् चेत् भवान् इत्थं कथयति यत् लोटः स्थाने पूर्वं परस्मैपदं भवति लोटः स्थाने पूर्वम् आत्मपदं भवति तत्र आत्मपदानां स्थाने परस्मैपदानां स्थाने तत्र हि इति भवति आत्मपदानां स्थाने स्व इति भवति स्थानिवत्त्वात् तत्र तिङत्वम् अर्थते अतः तिङन्तं पदं सुप्तिङन्तं पदं पदसंज्ञा भवति। अतः साक्षात् लोटः स्थाने हिस्सौ न करणीयौ यथा अत्र सूत्रे कथितं वर्तते इति प्रश्नस्य आशयः। एतस्मिन् विषये भाष्यकारः अत्र कथयति यत् लादेशौ हिस्सौ मा भूताम् इति भवतः कथनं वर्तते। किञ्च स्यात् लादेशौ हिस्सौ स्याताम् अर्थात् साक्षात् लोटः स्थाने चेत् हि इत्यस्य आत्मपद विषये परस्मैपद विषये हि इत्यस्य आत्मपद विषये स्व इत्यस्य विधानं भवति तर्हि किं स्यात्? उक्तं तत् तिङन्तं पदमिति संज्ञा न स्यात् मा भूदेव सुबन्तं पदम् इति पदसंज्ञा भविष्यति का हानिः? उच्यते अत्र
मा स्वाद्युत्पत्ति लकारस्य कृत्वात् प्रातिपदिकं तदाश्रयं प्रत्ययविधानम्। ये तो ही लकारः कृदतिङ् इति यदि कार्ये पठितः वर्तते सर्वेपि लकाराः अयमपि लोट् लकारः तस्य तर्हि तस्य लोट् इति लकारस्य प्रत्ययस्य लोट् प्रत्ययस्य तावत् कृत संज्ञा भवति कृदतिङ् इति सूत्रेण। तिङ् भिन्नाः प्रत्ययाः कृत संज्ञाः स्युः इति तत्र धातु अधिकारे विहिता तिङ् भिन्नाः प्रत्ययाः कृत संज्ञाः स्युः इति कथितं वर्तते। तेन कृत्वा अत्र लोट् निष्ठं यत् कृत्वधर्मः यः कृत्वधर्मः तस्य हि इत्यस्य स्थाने स्व इत्यस्य स्थाने अतिदेशे शसि तत्र तिङ् तत्र कृत्वं सिद्ध्यति कृदन्तत्वात् लुनिः इति लुनीत इति या लुनीस्व इति एतस्य कृत्वा तत्र कृदन्तत्वात् प्रातिपदिक संज्ञा स्यात् सूत्पत्त्यादिकमपि स्यात्। अतएव अत्रुच्यते लकारः कृत्तस्य कृत्वात् कृत् प्रातिपदिकम् इति प्रातिपदिक संज्ञा भविष्यत् तदाश्रया प्रातिपदिकाश्रया स्वाद्युत्पत्तिः भविष्यति। यदि स्वाद्युत्पत्तिः स्यात् तत्र सुपां श्रवणं प्राप्नोति। भवतः कथनम् उचितं वर्तते पद संज्ञा भविष्यति सुबन्त तत्र प्रातिपदिक सुबन्तत्वात् किन्तु चेत् अत्र प्रातिपदिकत्वात् स्वाद्युत्पत्तिः भविष्यति स्वाद्युत्पत्तौ सत्यां सुबन्तत्वात् संज्ञा भविष्यति तर्हि सुपां श्रवणमपि स्यात् यथा लुनिः इति स्यात् लुनीतः इति स्यात् या सामान्य पुस्तकतः लुनीतम् इति स्यात्। उच्यते अव्ययादिति सुब्लुक् भविष्यति। अत्र अनेन विहितौ यौ हि द्वौ हि स्वौ इति प्रत्ययौ तदन्तं तत्र भवति अत्र अव्ययसंज्ञा भवति। अव्यादासुपा इत्यनेन सुपः लुक् स्यात्। प्रश्नः भवति कथम् अव्ययत्वम्। उच्यते विभक्ति प्रतिरूपकाश्च निपाताः भवन्ति। विभक्ति प्रतिरूपकाः ये सन्ति ते निपाताः भवन्ति। अत्र किमस्ति लुनिः इति यत् स्वरूपं वर्तते लुनीत इति स्वरूपं वर्तते अधिश्व इति स्वरूपं वर्तते एतत् सर्वं स्वरूपं तावत् विभक्ति प्रतिरूपकमस्ति। अतः विभक्ति प्रतिरूपकत्वात् एतेषाम् अव्ययसंज्ञा भविष्यति अव्ययत्वात् लुक् भविष्यति। अतएव उच्यते यत् विभक्ति प्रतिरूपकाश्च निपाताः भवन्ति। निपात संज्ञा यदा भवति तर्हि स्वरादि निपातमपि वितरेण अव्यय संज्ञा भवति। निपातो अव्ययम् इति अन्य संज्ञा निपातः अव्ययम् इति अतो अन्वयोः तत्र भिन्ना भिन्ना संज्ञा। ये तर्हि भवान् सुलुनीः लुनीत्येवं लुनाति भवान् लुनीः लुनीः इत्येवं लुनाति तिङ् तिङ्गः इति निघातः न स्यात् प्राप्नोति। तदा उच्यते समसंख्यार्थं च हि स्वयोः परस्मैपदे आत्मनेपद ग्रहणं कर्तव्यम्। यत्र समसंख्याकं वर्तते समसंख्यार्थं च हि स्वयोः परस्मैपद आत्मनेपद ग्रहणं कर्तव्यम्। हि परस्मैपद संज्ञा भवति स्वः आत्मनेपदानाम्। अतः व्यतिकरो मा भूत् अतः व्यतिकरो न भवेत् इति कृत्वा एवं करणीयम्। उच्यते न वा त्वद्धमोः आदेश वचनम ज्ञापकम पदादेशस्य उच्यते इति न वक्तव्यम्। अत्र वैकल्पिकं यत् तद्धमोः आदेश वचनम ज्ञापकम वर्तते तो कस्य ज्ञापकम वर्तते पदादेशस्य पदस्य स्थाने अयमादेश पदादेशः न वा हि स्वयोः परस्मैपदात्म्य ग्रहणं कर्तव्यम्। हि स्वयोः विषये परस्मैपदात्म्यपदयोः ग्रहणं न करणीयम्। किं कारणं तद्धमो आदेश वचनं ज्ञापकं पदादेशस्य तद् ज्ञापकं भवति।
यदयं वाच तद्ध्वमोरित्यत्र तज्ज्ञाप्यति आचार्यः पदादेशौ हि स्वौ। हिस्सो तो पदोदेशो भवतः। तत्र पदादेशे पित्वात् आटोः प्रतिषेधः। पदादेशे किं भवति? पित्वात् पदादेशे पित्वाटोः पदादेशे पित्वाटोः प्रतिषेधः इति वार्तिकम्। तत्र पदादेशे पित्वस्य आटस्य प्रतिषेधो वक्तव्यः। एवं तत्र उच्यते पित्वस्य तावत् भवान् लुनिः लुनि इत्येवं लुनाति। आटः अत्र सोऽयं लुनिः लुनि इत्येवं लुनानि आडुत्सपचि इत्यनेन आट् इति भवति। पित्वस्य तावत् न वक्तव्यः पित्त प्रतिषेधे योग विभागः करिष्यते। अर्थात यह पित्तस्य विषये चिन्तनीयं वर्तते। तद विषये कहते यत् पित्त प्रतिषेधे योग विभागः करिष्यते। इह सेर ही भवति तथा अपिच्च भवति यावान् ही नाम इति। आटश्चापि न वक्तव्य आटि कृते साटकस्य आदेशः भविष्यति। यदा आट् भवति चेत् तर्हि आदेशः भवति तत्र नि इति आदेशः। स यतोहि प्रत्यग्रहणे तत्र यदागमः तद्गुणीभूता तद्ग्रहणेन गृह्यते इति रीत्या अत्र आगम विशिष्टस्य तस्य ग्रहणं स्यात्। तर्हि आगम विशिष्टस्य स्थाने सः आदेशः भवितुमर्हेत्। एवम् अत्र चिन्तितमस्ति। आटि कृते साटकस्य आदेशः भविष्यति। अत्र प्रश्नः भवति अत्र किं करणीयम्? इदमिह सम्प्रदार्यं निश्चेतव्यम्। आट् क्रियताम् आदेशः इति किमत्र कर्तव्यम्? आट् क्रियताम् आदेशः इति किमत्र कर्तव्यम्? अर्थात् आट् करणीयं वा आदेशो वा करणीयः किमत्र कर्तव्यम्? उच्यते परत्वात् आडागमः। परत्वात् आडागमः भवति तदा उच्यते नित्यः आदेशः कृतेपि आटि प्राप्नोति अकृतेपि। तो कृताकृत प्रसंगो विधिर्नित्यः इति नियमः वर्तते। यह आट् इति आगमः कृतेपि भवति अकृते प्राप्नोति। उच्यते आट् एवं उच्यते तत्र आट् अपि नित्यः कृतेपि आदेशे प्राप्नोति अकृते प्राप्नोति। उभयो नित्यता जाता तेन परत्वादेव सिद्ध्यते। उच्यते आट् नित्यः नास्ति अनित्यः अस्ति आट्। अन्यस्य कृतेपि आदेशे प्राप्नोति अन्यस्य अकृतेपि। यदा पूर्वं यदा आट् प्रवर्तते तत्र आदेशे अकृते प्राप्नोति अन्यस्य तत्र आदेशस्य कृते प्राप्नोति अन्यत्र आदेशस्य अकृते प्राप्नोति। तो अत्र किं भवति? शब्दान्तरं भवति। शब्दान्तरस्य प्राप्नो विधिर्नित्यो भवति अतः आट् अनित्यः भवति। पुनः अत्र प्रश्नः भवति यत् आदेशोऽपि अनित्यः वर्तते अन्यस्य कृते आटि प्राप्नोति अन्यस्य अकृते प्राप्नोति शब्दान्तरस्य प्राप्नुवन् विधिरनित्यो भवति इति तत्र चिन्तितवान्। तो एवं आट् अपि अनित्यः एवमेव आदेशोऽपि अनित्यः उभयोः अनित्यत्वं वर्तते। तर्हि किं स्यात्? तो यत्र उभयोः अनित्ययोः परत्वात् आडागमः अत्र स्यात्। आटि कृते साटकस्य आदेशः भविष्यति। इदं तर्हि सोऽहं भुङ्क्ष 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 इत्येवं भुनजै इति रूपं वर्तते। भुनजै भुनजा भाई एवं रूपेण अत्र भवति प्रयोगः। अतएव अत्र उच्यते आटि कृते साटकस्य आदेशः भविष्यति। तत्र आटि कृते साटकस्य अर्थात् तत्र आट् विशिष्टस्य
तत्र भविष्यति। इदं तर्हि प्रयोजनं सोहम भुंक्ते सोहम भुंक्ष इति भुनजै इति। अत्र सर्वलोप इति सूत्रेण अकारस्य लोपः भवति। समसंख्यार्थत्वं च अपरिहृतम् एतत्सर्वम्। एवं शोभनतया एतस्य प्रतिपादनं वर्तते तस्य ग्रन्थस्य। अग्रे तत्र वार्तिककारः वार्तिकं प्रस्तौति। सिद्धं तु लोट मध्यम पुरुषैक वचनस्य क्रिया संव्यवहारे द्विर्वचनात्। अर्थात अत्र सिद्धं तु लोट लकारः अत्र सिद्धं वर्तते। कथं? मध्यम पुरुषैक वचनस्य सिद्धं तु लोट मध्यम पुरुषैक वचनस्य क्रिया संव्यवहारे द्विर्वचनात्। क्रिया संव्यवहारे द्वित्व कथनात् अत्र उच्यते। सिद्धमेतत् कथं? लोट मध्यम पुरुषैक वचनस्य क्रिया संव्यवहारे तत्र द्वित्वस्य दर्शनात्। लोट मध्यम पुरुषैक वचनस्य क्रिया संव्यवहारे द्वे भवतः इति वक्तव्यम्। केन विहितस्य क्रिया संव्यवहारे लिट् मध्यम पुरुषैक वचनस्य द्विर्वचनम् उच्यते? तदा उच्यते अत्र यदा अयं प्रश्नः जिज्ञासा वा आगता तस्मिन् विषये अत्र उच्यते युगपदेव ज्ञापयति आचार्य। युगपद अर्थात एक कालावच्छेदेन विज्ञापयति। किं ज्ञापयति? भवति क्रिया संव्यवहारे लोट। क्रिया संव्यवहारे लोट लकारस्य प्रयोगः भवति। यदयं क्रिया संव्यवहारे लोट मध्यम पुरुषैक वचनस्य द्विर्वचनं शास्ति। क्रिया संव्यवहारे लोट मध्यम पुरुषैक वचनस्य यथा द्विर्वचनं शास्ति अनेन ज्ञायते यत् क्रिया संव्यवहारे लोट भवति। कुतो न खल्वत् ज्ञापकात् तत्र लोट भविष्यति न पुनर्य एव अभाव विशेष विहितः स यदि क्रियाव्यवहारे भवति तदा तस्य द्विर्वचनं सिद्ध्यति। एवं रूपेण अत्र एतस्यापि चिन्तनमस्ति। अग्रे तावत् विचारः भवति यत् कुतो नु खल्व एतद् ज्ञापकात् अत्र लोट भविष्यति न पुनः एव असौ अविशेष विहितः स यदा क्रियाव्यवहारे भवति तदा तस्य द्विर्वचनं भवति इति अत्र भाष्यकारः पुनः अत्र एतस्य विषये प्रतिपादयति। यतो हि यत् कथितं यदयं क्रियाव्यवहारे लोट मध्यम पुरुषैक वचनस्य द्विर्वचनं शास्ति तेन ज्ञायते यत् भवति क्रियाव्यवहारे लोट भवति अनेन इत्थं सिद्ध्यति। अत्र प्रश्नः सञ्जातः कुतो नु खल्वद् ज्ञापकात् अत्र लोट भविष्यति न पुनः एव असौ अविशेष विहितः। यदा एवं भूतः कश्चन पृच्छति तस्य विषये भाष्यकारः स्वयमेव उत्तरं ददाति। स यदा क्रिया संव्यवहारे भवति तदा तस्य द्विर्वचनं भवति। यदा क्रिया संव्यवहारे तदा द्विर्वचनं भवति। यदा भिन्नार्थे भवति तर्हि न भवति। एवं एतस्मिन् विषये चिन्तनमस्ति। अग्रे तावत् अत्रैव उच्यते यत् लोट मध्यम पुरुषैक वचने एव खल्वपि सिद्धं स्यादिमौ चाग्न्यौ। अर्थात अत्र किमस्ति? लोट मध्यम पुरुष वचने एव अत्र स्यात्। अत्र किमस्ति? यत् लोट मध्यम पुरुषैके वचने एव खल्वपि सिद्धं स्यात् इमौ चान्यौ हि स्वौ सर्वेषां पुरुषाणां सर्वेषां वचनानाम् इष्येते। तात्पर्यं किमस्ति एतस्य?
एष तात्पर्यं वक्ति एतस्य भाष्यकारः यत् स यदा क्रियासमव्याहारे भवति तदा तस्य दुर्वचनं भवति, यदा क्रियासमव्याहारे तस्य न भवति। तत्र विषय उचितं लोट मध्यम पुरुषैक वचने एव खल्वपि इमौ सिद्धम स्यादिमौ चान्यौ हिस्सौ, अन्यौ सिहो सर्वेषां पुरुषाणां सर्वेषां वचनानां स्थाने एतौ इष्यते। प्रश्नः भवति भवतां तस्य विधानं तथा भवितुमर्हेत् किन्तु सूत्रभेदः प्रवर्तेत। उच्यते यथा न्यासमेषु यादृशं स्वरूपं वर्तते तथैव भवतु, अत्र परिवर्तनं साम्प्रतं न करणीयम् इत्यर्थः। एवम् अत्र आयातं यत् लोट मध्यम पुरुषैक वचने एव खल्वपि सिद्धं स्यात् इमौ चान्यौ हिस्सौ। लोट मध्यम पुरुषैक वचने एव एतौ सिद्धौ अन्यौ हिस्सौ सर्वेषां पुरुषाणां सर्वेषां वचनानाम् इष्यते। यद्यपि सिद्धम् इत्थं भवति केवलं प्रथमैक वचने एव स्यात्, किन्तु इष्यते किं सर्वेषां स्थाने स्यात्। अतः भाष्यकारः कथयति सर्वेषां पुरुषाणां सर्वेषां वचनानाम् एतौ इष्येते। प्रश्नः भवति तर्हि सूत्रभेदः प्रवर्तते, सूत्रं च भिद्यते। भाष्यकारः प्रतिपादयति भवतूनां यदा सूत्रभेदस्य आपत्ति तर्हि यथा न्यासमेव अस्तु, यथा स्वरूपं वर्तते सूत्र तथैव स्वीकरणीयम्। ननु चोक्तं हिस्योः प्रश्नपदात्मनेपदग्रहणं लाभ प्रतिषेधार्थं समसंख्यार्थं चेति यत् पूर्वम् उक्तं तस्य किं स्यात्, तस्य कथनस्य तस्य तर्कस्य उच्यते सः दोषः न भवति। कथं योग विभागात् सिद्धं, योग विभागात् तत्सिद्धं भवति। कथं योग विभागात् सिद्धं भवति, योग विभागः करिष्यते समय व्याहारे लोट, क्रिया समय व्याहारे अर्थात क्रिया समय व्याहारे लोट भवति। तत्र ततः तत्र द्वितीयः योगः भवति लोटो हिस्सौ, लोटः स्थाने हिस्सौ भवतः लोट इत्यनुवर्तते लोटः यौ हिस्सौ तौ, लोटः यौ हिस्सौ तौ भवतः। कथं वाच तद्ध्वमो इत्यस्य का स्थितिः स्यात्, उच्यते वाच तद्ध्वं भाविनो लोट इत्येवं तत्रुच्यते। अर्थात तद्ध्वं भाविनः लोटः लोटः स्थाने अत्र एतौ भवतः। एवं क्रिया समय व्यवहारे लोट लोटो हिस्सौ वाच तद्ध्वमो इति सूत्रस्थ भाष्य ग्रंथस्य विचारः अत्र सज्जातः। अग्रे सूत्रं यद्वर्तते भाष्ये तत्सूत्रमस्ति यथा विध्यनुप्रयोगः पूर्वस्मिन् इति सूत्रमस्ति। अत्र कीदृशः विचारः तावत् उच्यते। पूर्वं काशिका ग्रन्थरीत्या अत्र विचारः भवति। काशिकाकारः एतस्य सूत्रस्य व्याख्यानं कुर्वन् कथयति पूर्वस्मिन् लोट विधाने यथा विध्यनुप्रयोगः भवति। पूर्वस्मिन् लोट विधाने अर्थात पूर्वस्मिन् पूर्वसूत्रात् लोटः लोट प्रत्ययस्य विधानं भवति, तर्हि लोट विधाने यथा विध्यनुप्रयोगः यथा विधि भवति इति करणीयम्। यस्मात् धातोः लोट विहितः स एव धातुः अनुप्रयोक्तव्यः, अन्यः कश्चन न प्रयोक्तव्यः इत्यर्थः। इति तत्र यथा विध्यनुप्रयोगः इत्यस्य तात्पर्यः। धातु संबंधे प्रत्यय विधानात् अनुप्रयोगः सिद्धः एव, अर्थात धातु संबंधे प्रत्यय विधानात् अनुप्रयोगः अपि सिद्धः एव तत्र विकरणीयः इत्यर्थः। यथा विध्यर्थम तु वचनम्, अर्थात एतत् वचनं यथा विध्यर्थम वर्तते तथा चैव उदाहरण तेनैव रूपेण तत्र एतस्य उदाहरणमपि दीयते। लुनिः लुनित्येवं लुनाति, छिनत्ति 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 इति न प्रयुज्यते। लुनिः इत्येवं लुनाति इत्येव प्रयुज्यते। अनुप्रयोगः अपि तस्यैव भवति। छिनत्ति छिनत्ति इति
तत्र एवं छिनि तत्र छिनि इति एवं छिनत्ति इति रूपम अत्र भवितुमर्हति, किन्तु लुनेलि इत्येवं लुनाति इत्यस्थाने छिनत्ति इति न करणीयं भवति इति मातुः कथनं वर्तते। इत्थमत्र काशिकाकारेण व्याख्यातम्। अग्रे काशिकाकारः तत्र एकं प्रयोगमपि प्रस्तौति उदाहरणत्वेन। ओदनं भुङ्क्ष सप्तुन् पिब धाना खाद इति इत्येवं यः अभ्यवहरति उच्चारयति, भोजन ओदनं भुङ्क्ष सक्तून् पिब धाना खाद इत्येवं अभ्यवहरति, सर्वविशेषभूता सर्वविशेषानुप्रयोगनिमित्त्यर्थं वचनम्। एतत् यद् वचनं वर्तते समुच्चये सामान्यवचनस्य, एतस्य मुख्यं तात्पर्यं किम् अस्ति? सर्वविशेषान् अनुप्रयोगनिवृत्त्यर्थं, सर्वविशेषानुप्रयोगनिवृत्त्यर्थं। तो एवं अत्र विचारः अत्र समागतः यत् अग्रे तत्र भवति विचारः। एवं यत्र ओदनं भुक्ष सक्तून् पिब धाना खाद इत्येवं अभ्यवहरति, सर्वविशेषानुप्रयोगनिवृत्त्यर्थं वचनम्। वचनस्य का आवश्यकता भवति? सर्वविशेषानुप्रयोगाणाम् अनिवृत्त्यर्थम्। तो अत्र अग्रेपि एतस्य विषये उच्यते यत् सर्वविशेषानुप्रयोग सर्वविशेष प्रयोगाः न भवन्ति इति कृत्वा अतः कृतं वर्तते। लाघवं च लौकिके शब्दप्रयोगे नात्रियते। लाभत्वं च लौकिके शब्दप्रयोग विषये स्वरविभाग विषये तत्र नाङ्गीक्रियते, न स्वीक्रियते। यथा आम्रवठ चित्रवर्ण एवं अत्र छन्दसितार्थः सम्बन्धे सर्वेषु लुङ् लङ् लिटः प्रत्ययः कथ्यन्ते, अन्यतरस्याम् इति वर्तते, तेषाम् अन्येपि लकाराः एवं रूपेण अत्र चिन्तितं वर्तते। अनन्तरस्याम् इति वर्तते, तेन अन्तत्वेपि तेषां भावना नास्ति। एवं एतस्य विषये कथितं वर्तते। अग्रे तत्र काशिकाकारः कथयति लाघवं च लौकिके शब्दव्यवहारे नाद्रियते। आम्र मठ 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 शंकर मठ कार अस्ति स्वरूपम् एतस्य यत् लावनं च लौकिके शब्दव्यवहारे नाद्रियते। लाघवं तत्र लौकिके शब्दव्यवहारे निस्ते श्वासम अट मठ मठ गंतव्यम अत जाइए। तत्रैव उच्यते यत्र आभ्रमठ आभ्रमठ आभ्रमठ। अग्रे तावत् उच्यते यत् वाक्यं च लौकिके वाक्ये एव भवति। वाक्यमेव वर्तते तत् लौकिके वाक्ये एव भवति, अन्यत्र न भवति। एवं रूपेण अत्र कार्यं भवति। अग्रे तत्र प्रयोगः वर्तते भाष्टमठ मकरमठ। एवं अत्र प्रयोगः एतस्य समयातः। अग्रे तत्र उच्यते एते सर्वे प्रयोगाः भवन्ति। कथं भवन्ति? उच्यते कारक भेदात्, कारकस्य भेदात् एतेपि तथा भवन्ति। क्रियाभेदे से सामान्य वचनता संभवत्येव। क्रियायाः साम्ये तत् समान वचनत्वं भवति तस्य धातोः। एवं रूपेण अत्र काशिका ग्रन्थे विचारः समागतः।
अत्र विषये भाष्यकारः किं प्रतिपादयति तावत् अवलोकनीयं वर्तते। किमर्थमिदमुच्यते अर्थात इस सूत्रस्य का आवश्यकता वर्तते। अनुप्रयोगः यथा स्यात् अनुप्रयोग विधानार्थम् एतत् सूत्रं वर्तते। भाष्यकारः नैतत् अस्ति एतत् प्रयोजनं एतस्य सूत्रस्य प्रयोजनमेव नास्ति। हि स्वौ अंतम अभिव्यक्तम यदनर्थकम् एतत् हि स्वान्तस्य अत्र विषये किं चिन्तनीयम् किमर्थमिदमुच्यते अनुप्रयोगो यथा स्यात् अनुप्रयोग विधानार्थम् इत्र वर्तते। नैतदस्य विपरीत प्रयोजनं भवितुमर्हति। हि स्वौ अंतम हि स्वान्तम अव्यक्त पदार्थकम् हि स्वौ अव्यक्त पदार्थकौ वर्तते। तेन अपरिसमाप्तः अर्थः अनयोः भवति इति कृत्वा अनुप्रयोगी भविष्यति। तदा भाष्यकारः कहते इदं तर्हि प्रयोजनं सामान्य वचनस्येति। सामान्य वचनस्येति एकं सूत्रम् आसीत् साम्प्रतं सूत्रस्य अत्र विषये किमस्ति अत्र विषयेपि उच्यते यत् यथा विधीति वक्ष्यामि यथा विधि यथा तत्र विधि वर्तते तम विधिम अनतिक्रम्य तत्कार्यं करणीयम्। तत्र अंतरेण वचनं यथा विध्यनुप्रयोगः भविष्यति वचनं विनापि तत्र अनुप्रयोगः भविष्यति एवं रूपेण अत्र समाहितम्। अग्रे तत्र विचारः भवति सामान्य वचनानुप्रयोगस्तु विशेष वचनस्य इति सामान्य वचनस्यैव अनुप्रयोगः भविष्यति लघुत्वात्। एवं एतस्य सूत्रस्यापि व्याख्यानं सम्पन्नम्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।